गणपती बाप्पा मंगलमूर्ती। मंगलम भगवान विष्णु मंगलम गरुडध्वजः मंगलम पुंडरीकाक्षं मंगलाय तनो हरिः। द्या की द्या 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 द्या। अस्तु श्रीर्मंगलानि भवन्तु। सुखकरता दुःखहरता वरदा विघ्नादे नुरवे मुरवे प्रेम कृपा देवाडे सर्वांगी सुंदर उडसेंदुराडे कंडी झळके माळ मुक्ता भळाडे जय देव रे देव रे मंगलमूर्ती हो श्री मंगलमूर्ती। दर्शन मात्रे मान स्मरणे मात्रे मा कामना पुरते जय देव रे देव रत्न घडित तुझ गौरी कुमरा चंदनारे उडे कुमकुम केशरा हिरे जडित मुकुट शोभतो बरा ऋणधुन तेनो बोरे चरणी घागरिया जय देव रे देव रे मंगलमूर्ती हो श्री मंगलमूर्ती। दर्शन मात्रे मान स्मरणे मात्रे मान कामना मूर्ती जय देव रे देव लंबोदर पीतांबर फणिवर बंधना सरळ सुंड वक्र तुंड त्रिनयना दास रामाचा वटपाहे सदना संकटी पावावे निर्वाणी रक्षावे सुरवर वंदना जय देव रे मंगलमूर्ती हो श्री मंगलमूर्ती। दर्शन मात्रे मान स्मरणे मात्रे मान कामना पुरते जय देव रे देव। सिंदूर लाल चढ़ायो आचा गजमुख को, आचा गजमुख को। धुंधीर लाल विराजे सुत गौरी हर को, सुत गौरी हर को। आतलिये गुड़ लाडू साये सुरवर को, साये सुरवर को। महिमा कहे न जाए लागत हूँ पद को। जय जय जी गणराज विद्या सुखदाता, विद्या सुखदाता। धन्य तुम्हारो दर्शन मेरा मन रमता। आष्टो सिद्धि दासे संकट को बैरे, दासे संकट को बैरे। विघ्न विनाशक मंगल मुहूर्त अधिकारे। कोटि सूरज प्रकाश ऐसे चब तेरे, ऐसे चब तेरे। गंडस्थल मद मस्तक झूले शशि बियारे। जय जय जी गणराज विद्या सुखदाता, विद्या सुखदाता। धन्य तुम्हारो दर्शन मेरा मन रमता। भाव भगत से कोहे शरणांगत आवे, कोहे शरणांगत आवे। संतत संपत सब ही भरपूर पावे। ऐसे तुम महाराज मोको अति भावे, मोको अति भावे। गोसावी नंदन निश दिन गुण गावे। जय जय जी गणराज विद्या सुखदाता, विद्या सुखदाता। धन्य तुम्हारो दर्शन मेरा मन रमता। कर्पूरगौरं कर्णावतारं संसारसारं मृगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवामि चैतन्नमामि मन्दारमालाञ्च कपालकाय कपालमालाश्च दिगम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय। जलेन शिथिलीकरणं देवानाम् अभिवन्दनं। घालिंग लोटांगल वंदीन चरण डोळ्यान पाहिन रूप तुझे प्रेमे अलिंगिन अनन्य पूजन भावे वाळिन मने नमा। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। कायेन वाचां मनसेन्द्रिये मा बुद्ध्यात्मना वा प्रकृति स्वभावत् करोमि यज्ञं सकलं परस्मै नारायणायति समर्पयामि। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरे श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं हरे। हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरिः ॐ यज्ञेन यज्ञमैरन्तरेवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानसटन्त यत्र पूर्वे साध्या सन्ति देवाः। ॐ राडादिराडाय प्रसह्य साहिणे नमो वयं वै श्रवणाय कुर्महे समय कामान काम कामाय मह्यं कामेश्वरो वै श्रवणो दधातु। कुबेराड वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठं राज्यं महाराजमाधिपत्यमयं समन्तपर्याय ईशात् सार्वभौमसारवायुषान्ताधात्परार्थात् पृथिव्ये समन्तपर्यन्ताळ एकराणीति तदतभेषश्लोकोभिगीतो मरुतः मरुतस्यापसङ्ग्रहे आवीक्षतस्य कामप्रियैर्विश्वे देवाः सभासद इति। नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तो गृहान् परमेश्वरः। ॐ वरवरस्वा श्री गणेशाय नमः। मन्त्रपुष्पाञ्जलि समर्पयामि। नमस्करोमि। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रा प्रचोदयात्। ॐ रामदूताय विद्महे कपिराजाय धीमहि तन्नो हनुमान् प्रचोदयात्। ॐ दत्तात्रेय विद्महे योगिराजाय धीमहि तन्नो दत्त प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। मंगलं भगवान् शंभुः मंगलं वृषभध्वज मंगलं पार्वती पुत्रो मंगलाय तनोहर। सर्वमंगलमांगल्ये शिवे सर्वार्थ साधिके शरणे त्र्यंबके गौरी नारायणे नमस्तुते। गणपति बाप्पा मंगलमूर्ति।